ॐ श्री परमात्मने नमः। श्रीभगवद्गीता चतुर्थाध्याय ज्ञानकर्मसन्न्यासयोग। श्रीभगवानुवाच इमा व्यवस्वते योगं प्राप्तवानहमव्ययम् विवस्वानमनवे प्रह मनुरुक्वाग्व्यब्रवीत्य एवं परम्परा प्राप्ता इमं राजसय विद्यु सकालनहे मुहूर्ता जगनष्ट परन्तप स एवाय मया तेद्य जगप्राप्ता पुरन्तना भक्तासि मे सखा चेति रहस्य यतदुत्तमम्। अर्जुन उवाच अपरभवत जन्म परजन्म व्यवस्वतः कथमेतद्यजानीया तौमादौ प्राप्तवानिति। श्रीभगवानुवाच बहूनि मे व्यतीतानि जन्मानि तव चार्जुन तन्याहो वेद सर्वाणि नौद्यवेथ परन्तप अजपि सन्मव्यायत्मा भूतानामीश्वरपि सना प्रकृति समधिष्ठाय सम्भवम्यद्मायया।